नमो नमः। अहमस्मि डॉक्टर गोविंद पौडेलः। अहं भारतीयज्ञानपरम्परामधि कांश्चन स्वीयान् विचारान् प्रकटीचिकीर्षामि। मान्याः, सेयं भारतीयज्ञानपरम्परा सर्वापेक्षया प्राचीना सत्यपि सर्वदा नवनवायमाना विलसति। अस्यां परम्परायां चत्वारो वेदाः, वेदानां षट् अङ्गानि, इतिहासः, पुराणानि इत्यादीनि नैकानि रत्नानि विद्योतन्ते, यानि भारतस्य गौरवं नितान्तं प्रतिष्ठापयन्ति। अस्याः परम्परायाः माहात्म्यं विलोक्य न केवलं भारतीयाः अपितु वैदेशिकाः अपि नितान्तं श्लाघन्ते एनां सरणिम्। अत एव वैदेशिकैरपि उच्यते, न जाने विद्यते किन्तन् माधुर्यमत्र संस्कृते, सर्वदैव समुन्मत्ताः येन वैदेशिकाः वयम् इति। एतादृशमहामहिमशालिनः भारतीयज्ञानपरम्पराविषयस्य माहात्म्यम् अस्माभिः सर्वदैव रक्षणीयं, प्रचारणीयञ्च। सेयं ज्ञानपरम्परा भारतीया न केवलं साम्प्रतिकं भारतदेशम् अपितु समग्रमपि विश्वं व्याप्नोति। अत एव अस्याः परम्परायाः संस्कृतभाषायाश्च व्यापकत्वम् आलक्ष्य भगवता महाभाष्यकारेण पस्पसाह्निके प्रत्यपादि, त्रयो लोकाः, सप्तद्वीपा वसुमती, चत्वारो वेदाः, तदङ्गानि, पुराणानि, इतिहासः, वाको वाक्यम् इत्येतावान् शब्दस्य प्रयोगविषयः इति। अतः अस्य साहित्यस्य प्रयोगविषयः भूयान् महान् वर्तते इत्यत्र नास्ति कस्यचनापि विदुषो वैमत्यम्। अत्र यद्यपि सन्ति बहूनि रत्नानि, तानि सर्वाण्यपि रत्नानि प्राचीनकाले यान्यासन् तानि अस्माभिः शिलालेखरूपेण, तत्र धातुलेखरूपेण, ताम्रपत्रादिषु वा भवेत्, स्वर्णपत्रादिषु वा भवेत्, तथैव भूर्जपत्रादिष्वपि अस्माभिः उपलब्धुं शक्यन्ते तानि रत्नानि। तेषां रक्षणाय च अस्माभिः उपायः कर्तव्यः। बहूनि तादृशानि वस्तूनि अप्रकाशितानि सन्ति, यानि नितरां भारतीयं गौरवं समेधयन्ते। अतः पाण्डुकलानां रक्षणं, पाण्डुलिपेः रक्षणम्, अध्ययनं, तत्तल्लिपीनां ज्ञानञ्च अत्यन्तम् आवश्यकम् अस्ति। अस्याः वैज्ञानिकत्वविषये किं ब्रूमः? प्रतिपदम् एकैकमपि विषयमादाय अस्य वैज्ञानिकत्वम् आलोच्यते चेत् तस्य कृते महान् विस्तरः अपेक्षते। यथा न्यायशास्त्रमस्ति, तस्य व्याप्तिः इति एको विषयः। तस्य सामान्यतः लक्षणम् एकमस्ति, बहुषु लक्षणेषु साध्याभाववदवर्तित्वम् इति। इदम् एकमेव लक्षणमादाय तत्तन्नैयायिकाः, तत्तच्छास्त्रीयाः नैकान् ग्रन्थान् प्राणयिषुः। एकम् एव वाक्यमादाय 10,000 पृष्ठात्मकं ग्रन्थं ते व्यलिखन् इति। यत् संक्षेपत्वं, संक्षेपेण सूत्ररूपेण यत् प्रतिपादनकला, सा भारतीयज्ञानपरम्परायामेव अस्ति। तत्र भारतीयज्ञानपरम्परासु अन्यतमम् अस्ति व्याकरणं शास्त्रं। तदधिकृत्य किञ्चित् तस्य वैज्ञानिकत्वम् अहं प्रस्तौमि। तत्र लाघवप्रियाः भवन्ति लोकाः। अतः लाघवमनुसृत्य भगवता पाणिनिना बहूनि सूत्राणि रचितानि। तत्र टी-संज्ञा, घू-संज्ञा, भ-संज्ञा इत्यादिरूपेण नैकाः संज्ञाः आविष्कृताः पाणिनिना। अतः लाघवप्रयुक्तं वैज्ञानिकत्वम् अपि पाणिनीयव्याकरणे राराज्यते। एवमेव शाब्दबोधप्रक्रिया इति काचित् विलक्षणा प्रक्रिया, या हि सर्वैरपि दार्शनिकैः सयुक्ति अत्यन्तं गभीरतया सा विचारिता वर्तते। चैत्रः गच्छति इति वाक्यं, तद् वाक्यं शब्दात्मकञ्च तद् वाक्यं श्रोतुः हृदयं प्रविश्य तत्र कथम् अर्थबोधं जनयति इति विषयः। अर्थबोधं जनयति इत्यत्र वैमत्यविरहेपि कथमर्थबोधं जनयति?
तत्र अर्थबोधे च कः प्रकारः कश्च विशेष्यः इत्यत्र विवादः वर्तते। तत्र वैयाकरणाः व्यापारमुख्यविशेष्यकं बोधम् अङ्गीकुर्वते, तार्किकाः प्रथमान्तार्थमुख्यविशेष्यकं बोधं स्वीकुर्वन्ति, मीमांसकाश्च आख्यातार्थभावनामुख्यविशेष्यकं बोधम् उररीकुर्वते। चैत्रः पचति इत्यत्र चैत्रस्य अभेदसम्बन्धेन आख्यातार्थकर्तरि अन्वयः, तथा च चैत्राभिन्नः यः कर्ता तद्वृत्तिर्व्यापारः, कर्तुश्च वृत्तित्वसम्बन्धेन व्यापारे अन्वयः, तथा धात्वर्थः यत् फलं तस्य च अनुकूलत्वसम्बन्धेन व्यापारे अन्वयः, चैत्राभिन्नः यः कर्ता तद्वृत्तिः अथ च विक्लित्यनुकूलः व्यापारः इति वैयाकरणमते धात्वर्थव्यापारमुख्यविशेष्यकः बोधः भवति। ईदृशेषु विषयेषु कथं लोकानां प्रामाण्यमस्ति इत्यपि विचार्यते। अनुभवः क्वचिदपि अपलापयितुं न शक्यते। अनुभवस्य अपह्नवः शास्त्रे न भवति। अत एव नैयायिकाः अनुभवम् आदायैव प्रयाति पुरुषस्तस्य पादयोरभिवादय इति उच्चार्यमाणे सति तत्पदार्थः पूर्वप्रधानपरामर्शी भवति। पूर्वञ्च कश्चित् चलनक्रियावान् पुरुषः, अतः तस्यैव प्राधान्यात् प्रथमान्तार्थमुख्यविशेष्यकः बोधः इति नैयायिकानामपि अनुभवः। एवं रीत्या अनुभवम् आदाय युक्ति च आदाय सर्वाः अपि विचाराः अत्र प्रवृत्ताः सन्ति इति। न केवलं शास्त्रं किमपि वदति चेत् तदेव प्रामाण्यं, तस्यैव प्रामाण्यम् इति नास्ति, अपि तु अनुभवः, युक्तिः, एतत् सर्वम् आलोच्य वैज्ञानिकत्वम् अत्र स्फुटं भवति। एकमेव सूत्रं वाह ऊठ इति पदद्वयात्मकं सूत्रम्, अस्यैव विचारः यदि क्रियते चेत् अत्र अन्तरङ्गपरिभाषा समायाति। तत्र अन्तरङ्गाणां काः परिभाषाः, के नियमाः इति महान् तत्र प्रयोगविस्तरः भवति, विषयविस्तरः भवति। एवं रीत्या परिमितैरेव शब्दैः, परिमितैरेव नियमैः अपरिमितान् शब्दान् वयं ज्ञातुं प्रभवामः। अत्र च उत्सर्गापवादशैली नितान्तम् उपकरोति। या हि शैली पाणिन्या आविष्कृता, कश्चित् उत्सर्गत्वेन नियमः, कश्चित् च अपवादत्वेन नियमः। आद्गुणः इति सूत्रम् उत्सर्गात्मकं शास्त्रं, वृद्धिरेचि इति सूत्रम् अपवादात्मकं शास्त्रं। तत्र उत्सर्गशास्त्रम् अपवादशास्त्रं बाधते इत्यादिरीत्या ये नियमाः कल्पिताः, ते नियमाः नितान्तं वैज्ञानिकतां भजन्ते। सूत्रशैली एवं च प्रतिपादनशैली भारतीयज्ञानपरम्परास्थशास्त्राणां वैशिष्ट्यमस्ति। एवमेव प्रकारेण सिद्धान्तभूतः कश्चन विलक्षणः अर्थः यद्यपि विद्यते, परन्तु तदर्थविस्फोरणाय कश्चन नियमः प्रतिपाद्यते वैज्ञानिकरीत्या। यथा वैयाकरणनिकाये वाक्यस्फोटः अतिनिष्कर्षे भवति, तथा चोक्तं श्रीमता भर्तृहरिणा वाक्यस्फोटोति निष्कर्षे तिष्ठति इति मतस्थितिः। तथापि तं वाक्यस्फोटं विज्ञातुं काठिन्यं निभाल्य वैयाकरणाः वैज्ञानिकपद्धतिम् अनुसृत्य तत्र प्रकृतिप्रत्ययविभागान् आविष्कुर्वन्ति। यद्यपि रामः गृहं गच्छति इति वाक्यादेव अर्थबोधः, तथापि अस्य पदस्य अयमर्थः, अस्य पदस्य अयमर्थः इति ज्ञापयितुं साक्षात् वाक्योच्चारणम् असम्भवं, प्रतिवाक्यं सङ्केतग्रहः असम्भवः। तत्र वैज्ञानिकत्वं न स्यात्। यथा हि उच्यते बृहस्पतिश्च प्रवक्ता इन्द्रश्चाध्येता दिव्यं वर्षसहस्रमध्येन कालो नान्तं जगाम इति। अतः तस्य अशक्यत्वात् तत्र वैज्ञानिकरीतिः समाश्रिता, तस्य विभागः क्रियते। तत्र वाक्ये पदविभागः, पदेपि प्रकृतिप्रत्ययविभागः। अतएव उच्यते उपायाः शिक्षमाणानां बालानाम् उपलालनाः असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते। प्रायः भारतीयज्ञानपरम्परायां
सामान्यानां मन्दमतीनाम् इयं धारणा विद्योतते यत् ते प्राचीनां कामपि पद्धतिं परिपालयन्ति, तत्र नूतना सृष्टिः नवीनः आविष्कारः न भवति, परन्तु अत्र तु सर्वदा परिष्कारः क्रियते। यावत् लक्ष्यप्राप्तिर्न भवति तावत् परिष्कारं कारं जनाः अग्रे वर्धन्ते इति शास्त्रस्यास्य वैशिष्ट्यमस्ति। अत एव नव्यन्यायपरम्परायां बहवः परिष्कारग्रन्थाः, व्याकरणपरम्परायामपि प्राचीनव्याकरणं तत्रापि नव्यव्याकरणपरम्परा, तत्तच्छास्त्रेषु मीमांसादिष्वपि तथाविधा परम्परा दृश्यते। अतः परिष्कारः आवश्यकः। परिष्कारार्थञ्च इयं भारतीयज्ञानपरम्परा प्रणाली अतीव उपयुज्यते। अतः भारतीयज्ञानप्रणाल्याः तदङ्गभूतानां सर्वासामपि विद्यानां रक्षणं, तदङ्गत्वेन यानि पाण्डुलिपि प्रभृतीनि तत्त्वानि सन्ति तेषामपि संरक्षणं च अस्माकं परमं कर्तव्यम् इत्येव लघुभिः वचोभिः किञ्चित् उपाद्य विरमामि। नमो नमः। नमस्काराः।